श्री शनि स्तोत्रम्। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः। छायात् गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान्। एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं। प्रत्यहं प्रातरुत्थाय यः पठेतु शनैस्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः। मार्तण्डजो यमः शौरिः पङ्गुशग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। श्रीराहुस्तोत्रम्। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं। सर्वरोगप्रशमनं विषभीतिहरं परं। सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः। सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली। भुजगेशस्तीक्ष्णदष्ट्रः क्रूरकर्मरहाधिपः। द्वादशे स्थानि नामानि नित्यं यो नियतः पठेत्। जपत्वा तु प्रतिमां लय्यां शीर्षजामास सुस्थितां। नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः। विधिना वह्निमादाय दूर्वान् आज्याहुतिक्रमात्। तन्मन्त्रेणैव जुह्याद्या वदष्टोत्तरं शतम्। हुत्यैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकम्। सर्वापदविनिर्वृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकरालवदन रविचन्द्रभयङ्कर। तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता। सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन्वरदायक। गरलादिगरालास्य गदान्मे नाशयाखिलान्। स्वरभानु सर्ववदन सुधाकर विमर्दन। सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा। सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा। सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात्। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद। सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः। तृतीयः पिङ्गलाक्षाक्ष चतुर्थो ज्ञानदायकः। पञ्चमः कपिलाक्षक्ष षष्ठः कालाग्निसन्निभः। सप्तमो हिमगर्भस्य धूम्रवर्णोऽष्टमस्तथा। नवमः कृतकण्ठस्य दशमः नरपीठगः। एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः
द्वादशैते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति। कुलुत्थधाने विल्लिख्येत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्ये च विधानतः। नीलघटं दशस्थाप्य दिवाकरनिशाकरौ केतु च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च धारयन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीत केतुः स्यात् तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीनवग्रहस्तोत्रम् योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनः शक्रः ग्रहपीडां व्यपोहतु। मुखं यः सर्वदेवानां सप्ताच्चिरमिद्युतिः चन्द्रसूर्योपरागोत्थाम् अग्निपीडां व्यपोहतु। यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रसूर्योपरागोत्थां ग्रहपीडां व्यपोहतु। रक्षो गणाधिपः साक्षात् प्रलयानलसन्निभः उग्रः करालो निरतिः ग्रहपीडां व्यपोहतु। नागपाशधरो देव सदा मकरवाहनः वरुणो जललोकेषु ग्रहपीडां व्यपोहतु। यः प्राणरूपो लोकानां वायुः कृष्णामृगप्रियः चन्द्रसूर्योपरागोत्थां ग्रहपीडां व्यपोहतु। योऽसौ निधिपतिर्देवः खड्गशूलोधरो वरः चन्द्रसूर्योपरागोत्थां कलुषं मे व्यपोहतु। योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रसूर्योपरागोत्थां दोषां नाशयतु ध्रुवम्। ॐ शान्तिः शान्तिः शान्तिः। श्रीशनिस्तोत्रम् सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेतु शनैस्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। श्रीराहुस्तोत्रम् शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि
श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः। सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली। भुजगेशस्तीक्ष्णदष्ट्रः क्रूरकर्मरहाधिपः। द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत्। जपत्वा तु प्रतिमां लय्यां शीर्षजामास सुस्थितां। नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः। विधिना वह्निमादाय दुर्वान् आज्याहुतिक्रमात्। तन्मन्त्रेणैव जुह्याद्या वदष्टोत्तरं शतम्। हुत्यैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकम्। सर्वापदविनिर्वृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकरालवदन रविचन्द्रभयङ्कर। तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता। सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन्वरदायक। गरलादिगरालास्य गदान्मे नाशयाखिलान्। स्वरभानु सर्ववदन सुधाकर विमर्दन। सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा। सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा। सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात्। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः। तृतीयः पिङ्गलाक्षाक्ष चतुर्थो ज्ञानदायकः। पञ्चमः कपिलाक्षक्ष षष्ठः कालाग्निसन्निभः। सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा। नवमः कृतकण्ठस्य दशमः नरपीठगः। एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः। द्वादशैते महाक्रूरा सर्वोपद्रवकारका। पर्वकाले पीडयन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः। पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति। कुलुत्थधाने विल्लिख्येत षट्कोणं मण्डलं शुभं। पद्ममष्टदलं तत्र विलिख्ये च विधानतः। नीलघटं च संस्थाप्य दिवाकरनिशाकरौ। केतु च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च धारयन् केतुं वरप्रदम्। ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां। कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीत केतुः स्यात् तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा। तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीनवग्रहस्तोत्रम्। योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः। सहस्रनयनः शक्रः ग्रहपीडां व्यपोहतु। मुखं यः सर्वदेवानां सप्ताच्चिरमिद्युतिः। चन्द्रसूर्योपरागोत्थाम् अग्निपीडां व्यपोहतु। यः कर्मसाक्षी लोकानां यमो महिषवाहनः।
चन्द्रसूर्योपराग्गोत्थां ग्रहपीडां व्यपोहतु। रक्षो गणाधिपः साक्षात् प्रलयानलसन्निभः उग्रः करालो निरतिः ग्रहपीडां व्यपोहतु। नागपाशधरो देव सदा मकरवाहन वर्णो जललोकेषु ग्रहपीडां व्यपोहतु। यः प्राणरूपो लोकानां वायुः कृष्णामृगप्रियः चन्द्रसूर्योपराग्गोत्थां ग्रहपीडां व्यपोहतु। योऽसौ निधिपतिर्देवः खड्गशूलोधरो वरः चन्द्रसूर्योपराग्गोत्थां कलुषां मे व्यपोहतु। योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रसूर्योपराग्गोत्थां दोषां नाशयतु ध्रुवम्। ॐ शान्तिः शान्तिः शान्तिः। श्रीशनिस्तोत्रम्। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेतु शनैस्तवम् तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। श्रीराहुस्तोत्रम्। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगेशस्तीक्ष्णदष्ट्रः क्रूरकर्मरहाधिपः। द्वादशे स्थानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां लय्यां शीर्षजामास सुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः। विधिना वह्निमादाय दुर्वान् आज्याहुतिक्रमात् तन्मन्त्रेणैव जुह्याद्या वदष्टोत्तरं शतम्। उत्तैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकम् सर्वापदविनिर्वृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकरालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलादिगरालास्य गदान्मे नाशयाखिलान् स्वरभानु सर्ववदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा
सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात्। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षाक्ष चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षक्ष षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति कुलुत्थधाने विल्लिख्येत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्ये च विधानतः नीलघटं दशस्थाप्य दिवाकरनिशाकरौ केतु च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च धारयन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीत केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीनवग्रहस्तोत्रम्। योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनः शक्रः ग्रहपीडां व्यपोहतु मुखं यः सर्वदेवानां सप्ताच्चिरमिद्युतिः चन्द्रसूर्योपरागोत्थाम् अग्निपीडां व्यपोहतु यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रसूर्योपरागोत्थां ग्रहपीडां व्यपोहतु रक्षो गणाधिपः साक्षात् प्रलयानलसन्निभः उग्रः करालो निरतिः ग्रहपीडां व्यपोहतु नागपाशधरो देव सदा मकरवाहनः वरुणो जललोकेषु ग्रहपीडां व्यपोहतु यः प्राणरूपो लोकानां वायुः कृष्णामृगप्रियः चन्द्रसूर्योपरागोत्थां ग्रहपीडां व्यपोहतु योऽसौ निधिपतिर्देवः खड्गशूलोधरो वरः चन्द्रसूर्योपरागोत्थां कलुषं मे व्यपोहतु योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रसूर्योपरागोत्थां दोषां नाशयतु ध्रुवम्। ॐ शान्तिः शान्तिः शान्तिः। श्रीशनिस्तोत्रम्। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेतु शनैस्तवं तस्य सर्वे ग्रहाः साधु
भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजूयमः शौरिः पङ्गुशग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वावस्वन्तर्दशासु च श्रीराहुस्तोत्रम् शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगेशस्तीक्ष्णदष्ट्रः क्रूरकर्मरहाधिपः। द्वादशे स्थानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां लय्यां शीर्षजामास सुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दुर्वान् आज्याहुतिक्रमात् तन्मन्त्रेणैव जुह्याद्या वदष्टोत्तरं शतम् उत्तैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकम् सर्वापदविनिर्वृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकरालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलादिगरालास्य गदान्मे नाशयाखिलान् स्वरभानु सर्ववदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात्। श्रीकेतुस्तोत्रम् मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षाक्ष चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षक्ष षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोऽष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति। कुलुत्थधाने विल्लिख्येत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्ये च विधानतः नीलघटं दशस्थाप्य दिवाकरनिशाकरौ केतु च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च धारयन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं
केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीता केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीनवग्रहस्तोत्रम्। योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनः शक्रः ग्रहपीडां व्यपोहतु। मुखं यः सर्वदेवानां सप्ताच्चिरमिद्युतिः चन्द्रसूर्योपरागोत्थाम् अग्निपीडां व्यपोहतु। यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रसूर्योपरागोत्थां ग्रहपीडां व्यपोहतु। रक्षो गणाधिपः साक्षात् प्रलयानलसन्निभः उग्रः करालो निरतिः ग्रहपीडां व्यपोहतु। नागपाशधरो देव सदा मकरवाहन वरुणो जललोकेषु ग्रहपीडां व्यपोहतु। यः प्राणरूपो लोकानां वायुः कृष्णामृगप्रियः चन्द्रसूर्योपरागोत्थां ग्रहपीडां व्यपोहतु। योऽसौ निधिपतिर्देवः खड्गशूलोधरो वरः चन्द्रसूर्योपरागोत्थां कलुषां मे व्यपोहतु। योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रसूर्योपरागोत्थां दोषां नाशयतु ध्रुवम्। ॐ शान्तिः शान्तिः शान्तिः। श्रीशनिस्तोत्रम्। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेतु शनैस्तवम् तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। श्रीराहुस्तोत्रम्। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगेशस्तीक्ष्णदष्ट्रः क्रूरकर्मरहाधिपः। द्वादशे स्थानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां लय्यां शीर्षजामास सुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः। विधिना वह्निमादाय दुर्वान् आज्याहुतिक्रमात् तन्मन्त्रेणैव जुह्याद्या वदष्टोत्तरं शतम्। उत्तैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम्
सर्वापदविनिर्वृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकरालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलादिगरालास्य गदान्मे नाशयाखिलान्। स्वरभानु सर्ववदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा। सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात्। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षाक्ष चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षक्ष षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति। कुलुत्थधाने विल्लिख्येत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्ये च विधानतः। नीलघटं च संस्थाप्य दिवाकरनिशाकरौ केतु च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च धारयन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीत केतुः स्यात् तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीनवग्रहस्तोत्रम्। योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनः शक्रः ग्रहपीडां व्यपोहतु। मुखं यः सर्वदेवानां सप्ताच्चिरमिद्युतिः चन्द्रसूर्योपरागोत्थाम् अग्निपीडां व्यपोहतु। यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रसूर्योपरागोत्थां ग्रहपीडां व्यपोहतु। रक्षो गणाधिपः साक्षात् प्रलयानलसन्निभः उग्रः करालो निरतिः ग्रहपीडां व्यपोहतु। नागपाशधरो देव सदा मकरवाहन वरुणो जललोकेषु ग्रहपीडां व्यपोहतु। यः प्राणरूपो लोकानां वायुः कृष्णामृगप्रियः चन्द्रसूर्योपरागोत्थां ग्रहपीडां व्यपोहतु। योऽसौ निधिपतिर्देवः खड्गशूलोधरो वरः चन्द्रसूर्योपरागोत्थां कलुषं मे व्यपोहतु। योऽसौ शूलधरो रुद्रः
शङ्करो वृषवाहन चन्द्रसूर्योपरागोत्थां दोषां नाशयतु ध्रुवम्। ॐ शान्तिः शान्तिः शान्तिः। श्री शनिस्तोत्रम्। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायात् गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं। प्रत्यहं प्रातरुत्थाय यः पठेतु शनैस्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुशग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। श्रीराहुस्तोत्रम्। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगेशस्तीक्ष्णदष्ट्रः क्रूरकर्मरहाधिपः। द्वादशे स्थानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां लय्यां शीर्षजामास सुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः। विधिना वह्निमादाय दुर्वान् आज्याहुतिक्रमात् तन्मन्त्रेणैव जुह्याद्या वदष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापदविनिर्वृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकरालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलादिगरालास्य गदान्मे नाशयाखिलान् स्वरभानु सर्ववदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात्। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षाक्ष चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षक्ष षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य
धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति कुलुत्थधाने विल्लिख्येत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्ये च विधानतः नीलघटं दशस्थाप्य दिवाकरनिशाकरौ केतु च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च धारयन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीत केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत् श्रीनवग्रहस्तोत्रम् योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनः शक्रः ग्रहपीडां व्यपोहतु मुखं यः सर्वदेवानां सप्ताच्चिरमिद्युतिः चन्द्रसूर्योपरागोत्थाम् अग्निपीडां व्यपोहतु यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रसूर्योपरागोत्थां ग्रहपीडां व्यपोहतु रक्षो गणाधिपः साक्षात् प्रलयानलसन्निभः उग्रः करालो निरतिः ग्रहपीडां व्यपोहतु नागपाशधरो देव सदा मकरवाहनः वरुणो जललोकेषु ग्रहपीडां व्यपोहतु यः प्राणरूपो लोकानां वायुः कृष्णामृगप्रियः चन्द्रसूर्योपरागोत्थां ग्रहपीडां व्यपोहतु योऽसौ निधिपतिर्देवः खड्गशूलोधरो वरः चन्द्रसूर्योपरागोत्थां कलुषं मे व्यपोहतु योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रसूर्योपरागोत्थां दोषां नाशयतु ध्रुवम् ॐ शान्तिः शान्तिः शान्तिः।